द्रष्टुमव्यागतो रणम् उपागम्य ब्रविद्रामम् अगस्यो भगवान् ऋषिः राम राम महाभाहो शृणुगुह्यं च नान्दनम् येन वत्सा समरे विजयिष्यसि आदित्य हृदयं पुण्यम् सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शुभं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयश्व विवस्व भास्कर भुवनेश्वर सर्वेवात्मकोश तेजस्वी यश्वी पावन एष देवासुरगना लोकान् पातिगभस््रह्मश् विष्णुशिवस्कपति महेन्द्रोद्त्लों सोमोय पति पितरो वसव साध्या अश्विनौ मरते मनु वायुर्णी प्रजा ऋतुकर्ता प्रभाकर आदि सविता सूर्य गगपूषा गिमा सुवर्ण सद भाणुरण्यता हरिदशः साक्षि सप्त सप्तमरीचिमान त्रिविरोन्मदन शम्भु स्वसमाताण्डकोऽशुमान् हिरण्यगर्भशिशिरस्तपनो भास्करो रः अग्निगर्भोदिते पुत्रः पुत्रा व्योमनादस्तमो भेदी भेदीरुग्य दुःसामपारगः घनभृष्टिरपा मृत्रोविन्द्यविदीप्लवङ्गमः आतपि मण्डली मृत्युपिङ्गल सर्वतापनः ो महाजारोद नक्षत्रग्रतापो विश्व तेजसम तेजस्वी द्वादात्म नमोस्तुते नम पूर्वाय गि पश्चिम आद्रिए नम ज्योतिर्गना पतए दीनाधिपत दि नम नमः जय जया भद्रा हरिएश्वाय नमो नमः नमो नम सहस्राशो आदिताय नमो नम नम उग्राय वीराय सारंगाय नमो नम नम पद्मबोधाताय नमो नम ब्रह्मेशेना नच्युतेशा सूर्यादित वर्चसेसे बास्वते सर्वृक्षा रौद्रा वृक्षे नम तमज्ञा हिमग्नाय शत्रुघ्नाय मितात्मने खुतग नग्नाय देवाय ज्योति शाम्पते नमः तब्त चामी कराबाय वहि नये विश्व नमस्तमो बिनिग्नाय रवये लोक साक्षीने नाशेत्ते शवाय शे बूतम् तदे वसुजति प्रभुः तायत्वेश तपत्वेश वर्षत्वेश गबस्ति भी हि एश शुप्ते शुजागति ఏషైవానిహోత్రం చలం చైవ్వానిహోత్రిణ వేదా క్రతవశ్చైవ క్రతూనా ఫలమే చాని కృత్యానికేషు సర్వేషా రవి ప్రభు ఎనమాపత్సూకర్షు కారేషు భయూ చీర్తయన్ పురుష కశ్చివ రాఘవ పూజ్వైనకాగ్రో దేవేవా జగద్గతి एतत् त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् महाबाहो रावणत्वं वरिष्यसि एवमुक्त्वा तदागस्यो जगमाचरदागतम् एतत् श्रुत्वा महातेजा नष्टशोकोऽभवत्तदा धारयामास सुप्रीतो राघवप्रियतात्मान् आदित्यं प्रेक्षवा तु परं हर्षमवाप्तवान् तिराचम्य शुचिर्भूत्वा धनुराधाय वीरवाल रावणं शुष्टात्मा युद्धाय समुपागमत् सर्वयते माता तस्य धृतो भवत् अदर वीरवद गिरीक्ष मुदितमनाः परमं प्रविष्यमानः संशयं विदित्वा सुरगणमध्य गतो वचस्वरेति इति आदित्यहृदयं सम्पूर्णं धन्यवादं